प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते। श्री पद्मिनी संज्ञा छाया उषा समेत सवितृ सूर्य नारायण परब्रह्मणे नमः। अनेक कोटि प्रार्थना नमस्कारान् समर्पयामि नमः। सर्वेषाम् अस्माभिः क्रियमाणा वाचस्पति वैदिक संस्थापनं वेदमुद्रा न्यूमरालजी वेदमयी द्वारा क्रियमाणा श्री राजश्यामला नवरात्रि महोत्सव संकल्पकर्तॄणां यजमानानां सर्वेषां सहकुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजयाभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं सर्वेषां श्री पद्मिनी संज्ञा छाया उषा समेत सवितृ सूर्य नारायणानुग्रह प्रसाद सिद्ध्यर्थम रथसप्तमी महापर्वदिने मित्र रवि सूर्य भानु खग पोष हिरण्य गर्भ मरीत्स्यादित्य सवित्रर्क भास्कर देवता स्वरूप श्री सवितृ सूर्य नारायण सुप्रीत्यर्थम सुप्रीति द्वारा सर्वेषां शरीरेषु वर्तमान वर्तिष्यमाण वातपित्तश्लेष्मा कफोद्भव नाना कारण निमित्त ज्वर धातुक्षय व्रणमेह मधुमेह अधिक रक्त प्रसरण अल्प रक्त प्रसरण हृद्रोग इत्यादि महाभयंकर व्याधि भय निवृत्ति द्वारा शताधिक वर्ष सुख जीवन सिद्ध्यर्थं పెట్టుకోండి కాదు సెట్ చేసేసి श्री सूर्यनारायण सुप्रीत्यर्थम अरुण मंत्र पारायणं करिष्ये। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्कलर्धया वायुवश्वारश्मिपदयः मरीत्स्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुत महानाम्नेर्महामानाः महसो महसस्वः देवीः पर्जन्यसुवरीः पुत्रवत्वाय मे सुत अपाश्निष्णिमपारक्षः अपाश्निष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवी ऋतोहिता वज्रं देवी रजितागुश्च भुवनं देवसुवरीः आदित्या नदितिं देवीं योनिनोर्ध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु तथास्तु। ओम स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्मात् भवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीव प्रभवात् काचित् अक्षय्य आत्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सोरुस्सती न निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरगुश्रिताः अनुषश्च महशश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुस्सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्वः प्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकं हिशिरो नानामुखे कृत्स्नं तदृतुलक्षणम् उभयतः सप्तेन्द्रियाणि
जल्पितन्त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्य जतन्ते अन्यतो विषुरूपेह नीद्यौरिवासि विश्वाहि माया अवसि स्वधावः भद्राते पूषन्निहरातिरस्त्वति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमगं रूपम् योऽस्य महानर्थ उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति स्तमाहरणं दद्यात् साकञ्जानागुं सप्तथमाहुरेकजं षडद्यमारुषयो देवजा इति तेषामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि रूपशः को नु मर्यामिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्याज सखिविदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदीगुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति अर्तुरुतुनानुद्यमानः विननाथाभिधावः षष्टिश्चत्रिगुंशकावल्गाः शुक्लकृष्णौ च शाष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत् प्रथमस्मृतः अमो नादयतेत्यन्यान् अमोघुश्च परिरक्षतः एता वाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः अर्तूनान्तन्निबोधत शुक्लवासा रुद्रागणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा प्रतिख्येन सह विश्वरूपाणि वा सागुंसि आदित्यानां निबोधत संवत्सरेणं कर्मफलं वर्षाभिर्ददतागुं सः अदुःखो दुःखचक्षुरिव तद्मापयितैव दृश्यते शीतेन व्यथयन्निव दुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषि या वै प्रजा भृग्गुष्यन्ते संवत्सरात्ता भृग्गुष्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वरुषाभ्य इत्यर्थः। ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सवितृसूर्यनारायण परब्रह्मणे नमः। ओम अक्षयदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्गणन्नास्ति अर्भोणान्तन्निबोधत कनकाभानि वा सागुंसि अहतानि निबोधत अन्नमश्नीतमृज्मीत अहं वो जीवनप्रदः एता वाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोन्वन्तो भिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेः अपध्वस्तैर्वस्तिवर्णैरिव विशिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषी विद्यात् अक्ष्णयोः क्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एता वाचः प्रवदन्ति वैद्युतो यान्ति शैशिरीः ताग्निः पवमाना अन्वईक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेहवस्व तपसः मरुतः सूर्यत्वचः शर्वसप्रथा आवृणे। ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सर्वेषां सवितृसूर्यनारायण प्रसाद सिद्धिरस्तु तथास्तु। ओम अतिताम्राणि वा सागुंसि अष्टिवज्रशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वासश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृक्कच्च न विद्यते दिव्यस्यैका धनुरार्त्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ज्यामच्छनत्स्वयं तदिन्द्रधनुरित्यज्यौ अभ्रवर्णेषु चक्षते एतदेव संयोर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरार्त्निः शिर उत्पिपेष सप्रवर्ग्यो भवतु तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य सशिरः प्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद। ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सर्वेषां संकल्पकर्तॄणां श्री पद्मिनी संज्ञा छायोषा समेत सवितृसूर्यनारायण प्रसाद सिद्धिरस्तु।
ओम अत्योर्थवा क्षोतिरश्चात् शिशिरः प्रदृश्यते नैव रूपन्न वा सागुंसि न चक्षुः प्रतदृश्यते अन्योन्यन्तो न हि गुस्रातः सतस्तद्देवलक्षणं लोहितोक्ष्णिशारशीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषिण्यञ्जलिकां त्वं करोषि निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्व अर्थवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद सखलु संवत्सर एतैः सेनानीभिः सह इंद्राय सर्वान् कामान् अभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुंशमतिमतिष्ठतु या नः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रस्यध्मन्तम् उपस्नुहितं नृमणामधद्रामिति एतयैवेन्द्रः सलावृक्या सह असुरान् परिवृश्चति पृथिव्यगुंशमति तामन्वस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्य अन्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति भ्रश्यते स्वर्गाल्लोकात् इत्यऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुं सनिर्वचनाः ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सवितृसूर्यनारायणप्रसादसिद्धिरस्तु तथास्तु ओं आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ओम आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः तेऽस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहानानपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कश्यपरोचनावतु इन्द्रियावत् पुष्कलं चित्रभानो यस्मिन् सूर्यार्पिता सप्तसाकं तस्मिन् राजानमधिविश्रये ममिति ते यस्मै सर्वे कश्यपात् ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति भ्रस्ताकर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीरुषण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेतान् सप्तसु ऊर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव नौ कश्यप इति उभौ वेदयिते न हि शेकुमिव महामेरुं गन्तुम् अपश्यमहमेतत् सूर्यमण्डलं परिवर्तमानं गार्ग्यः प्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपटरपतङ्गा निहने तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेते पतिभिर्दक्षिणावानो ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तर्त्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोतार अर्त्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राज अर्तून् करोति एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतगो शतं भूमिः उत स्युः नत्वा वज्रं सहस्रगं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वम् तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्चेति ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सर्वेषां संकल्पकर्तॄणां श्री पद्मिनी संज्ञा छाया उषा समेत सवितृ सूर्यनारायण सुप्रीति द्वारा संपूर्ण शरीरारोग्यता प्राप्तिरस्तु। ఇక్కడ విసంకర ఉంటుంది చూడండి పైన నెమ్మదిగా చేసుకుంటాం. ఓం క్వేదమభ్రన్నివిశతే క్వాయగం సంవత్సరోమిథః క్వాహ క్వేయం దేవరాత్రి క్వమాసా అర్ధవశ్రితాః అర్ధమాసా ముహూర్తాః నిమేషాస్తుటిభిः సహ क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति कालाप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपः प्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ चरोदसी
किग्गुस्विदत्रान्तराभूतं येने मे विधृते उभे विष्णुना विधृते भूमि इति वत्सस्य वेदना इरावती धेनुमतिः भूतं सूयवसिनी मनुषे दशस्य यष्टभ्नाद्रोदसी विष्णवेते दाधर्त पृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं च तुं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युं पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्त्वद्ब्रह्मन् प्रब्रूहि यदि वेत्था सतो गृहान् कश्यपादुदिताः सूर्याः पापान् निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपाण्यपादकेशासः तत्र ते यो निजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानाः स्वकर्मभिः आशातिकाः कृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुतमो भवति कश्यपस्यातिथिः सिद्धागमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिरः दीर्घश्रुतमः इन्द्रस्य घर्मो अतिथिरिति कश्यपः पश्यको भवति यत्सर्वं परिपश्यतीति सौक्ष्म्यात् तथाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन यसुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् योध्यस्मज्जुहुराणमेनः भूयिष्ठान्तेन मोक्तं विधेमेति ओं भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सर्वेषां सवितृसूर्यनारायण प्रसादसिद्धिरस्तु तथास्तु। ओम अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पंक्तिराधाश्च सप्तमः विसर्पे वाष्टमोऽग्नीनाम् एतेष्टौ वसवः क्षिता इति यथर्त्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतक आर्चिश्चेति अथवा योरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाना व्यवदाताः याश्च वासुकि वैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासः पाराशर्यः विद्युतमेवाहं मृत्युमयीच्छमिति नत्वकामगुंहन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राट् अङ्घानिर्बम्भारिः हस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सुऊर्यवर्चाः कृतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अथ निगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः श्वापयो गृहमेध आश्चेत्येते ये चेमेशिमिभिद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति पृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमोल्लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः
ब्रह्मणा वीर्यावता शिवानः प्रदिशो दिशः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सर्वेषां पद्मिनी संज्ञा छायोषा समेत सवितृसूर्यनारायण प्रसाद सिद्धिरस्तु। ओम सहस्रवृदयं भूमिः परं व्योम सहस्रवृतो अश्विना भुज्यो नासत्य विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योम मिथुनन्तातुर्यथो पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषरूपेह नीद्यौरिवस्थः विश्वाहि मायावथ स्वधावन्तौ भद्रावां पूषणा विहरातिरस्तु वास आत्यौ चित्रौ जगतो निधानौ द्यावा भूमि चरथः सगुं सखायौ तावश्विना रासभ आश्वाहवं मे शुभस्पति आगतगुं सूर्यया सह त्युग्रोह भुज्युमश्विनोद मेघे रयिन्न कश्चिन्ममुर्वां अवाहाः तमोहथर्नोभिरात्मन्वतेभिः अन्तरिक्षप्रड्भिरपोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्या भुज्युमोहथोः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथ ईशतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्रातिशाम्बरः आपपूर्षम्बरश्चैव सवितारे पसो भवतु त्यगुं सुतृप्तं विदित्वैव बहुसोमगिरं वशी अन्वेततुग्रो वक्रियान्तम् आयसूयात् सोमतृप्सुषु ससङ्ग्रामस्तमोद्योत्योतः वाचो गाः पिपाति ततु सतद्गोभिस्तव आत्येत्यन्ये रक्षसानन्विताश्च ये अन्वेते परिवृत्यास्तः एवमेतौ स्थो अश्विना ते एतेद्योः पृथिव्योः अहरहर्गर्भं दधाथे तयोरेतौ वत्सावहो रात्रे पृथिव्या अहः दिवो रात्रिः ता अभिसृष्टौ दंपती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नो अग्निः ताम्रो अरुणः ता अभिसृष्टौ दंपती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दंपती एव भवतः तयोरेतौ वत्सौ उष्मा च निहारश्च वृत्रस्योष्मा वैद्युतस्य निहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणं यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणं प्रजयिष्णुः प्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तञ्चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः। ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सर्वेषां सवितृसूर्यनारायण प्रसादसिद्धिरस्तु। ओं पवित्रवन्तः परिवाजमासते पितैषां प्रत्नोऽभिरक्षते व्रतं महस्समुद्रं वरुणस्थिरो दधे धीरा इच्छे कुर्धरुणेश्वारभं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता सैद्वहन्तस्तत्समाशत ब्रह्मादेवानाम् असतः सद्येतदक्षुः ऋषयः सप्तात्रिश्च यतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः शङ्कृतो वसन् अथ सवितुष्यावाश्वस्यावर्तिकामस्य अमीयरुक्षा निहिता स उच्च नक्तन्तदृश्रे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकषच्चन्द्रमा नक्षत्रमेति भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि अपागोहत सवितातृभेनु सर्वान् दिवो अन्धसः नक्तन्तान्यभवन् दृशे अस्थियस्थना सम्भविष्यामः नाम नामैव नाम मे न पुंसकं पुमागुस्त्रियस्मि स्थावरोऽस्म्यथ जङ्गमः यजे यक्षयष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनुबन्धियोऽस्म्यहं विभुः स्त्रियः सतीः ता उमे पुगुंस आहुः पश्य दक्षण्वान्न विचेतदन्धः कविर्यः पुत्रः स इमाचिकेत
यस्ताभिजानात् स वितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवः प्रत्यमुञ्चतु तमजिह्वासश्चत ऊर्ध्वमूलमवाक्छाखं वृक्षं यो वेद सम्प्रति न स जातु जनश्रद्धध्यात् मृत्युर्मा मारयादितिः हसितगं मृदितं गीतं वीणापणवलासितं मृतं जीवं च यत्किञ्चित् अंगानि स्नेव विद्धिततु अतृष्यग्गुस्तृष्यध्यायतु अस्माज्जाता मे मिथो चरन्नो पुत्रो निरृत्या वै देहः अचेता यश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवः प्रत्यमुञ्चतु सोऽजिह्वो असश्चत नैतमृषं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् मिथौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रथं तिष्ठ एकाश्वमेकयोजनम् एकचक्रमेकधुरं वा तद्ध्राजिगतिं विभो नरिष्यति न व्यथते नास्याक्षो यातु सज्जति यच्छ्वेतान् रोहिताकुश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया च तशभश्च स्वभूते द्वाभ्यामिष्टये विगुंशत्या च तिसृभिश्च वहसे त्रिगुंशता च नियुद्भिर्वाय विहता विमुञ्च ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम आतनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्ये चंद्रवर्णानां गर्भमाधेः यः पुमानो इतस्सिक्तगुं सूर्यगतं चंद्रमसे रसंकृधि वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असंख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा के चिन्निये मुरिन्नपाशिनः तथन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा के चिन्निये मुरिन्नपाशिनः निधन्वेवताङ्मि अणुभिश्च महद्भिश्च। निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राया हि सहस्रयुको अग्निर्विभ्राष्टिवसनः वायुश्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणश्वस्य मेने गौरावस्कन्दिन्नहल्यायै जार कौशिकब्राह्मणगौतमब्रुवाण अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डहस्ताः खादग्धतः इतोर्द्राः पराङ्गताः उक्तगुस्थानं प्रमाणं च पुरयिता बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रथेनोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेषो वा सागुंसि च कालावयवानामितः प्रतीज्य वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रौहिणो मीमागुंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरनमसि ब्रह्मण उदीर्णमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। अपक्रामत गर्भिण्यः अष्टपत्राम् अष्टपत्नीं इमामहे
ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सर्वेषां पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्य नारायण प्रसाद सिद्धिरस्तु तथास्तु। यथास्थानं गर्भिण्यः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामा पशूनां मामम प्राणा नादायोदगाः असवयोस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मामम प्राणानादायास्तङ्गाः असौय आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामा पशूनां मामम प्राणैरापूरिष्ठाः असवयोपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामा पशूनां मामम प्राणैरपक्षेष्ठाः अमोनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपतमोत्सृपत इमे मासाश्चार्धमासाश्च स सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपतमोत्सृपत इम अर्थवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपतमोत्सृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपमोत्सृप इदमः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपमोत्सृप यगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपमोत्सृप ओं भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगुं रेड्ढवं भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सर्वेषां सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु तथास्तु। ओं अधादित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्थाने स्वतेजसा भानि रुद्राणामादित्यानागुस्थाने स्वतेजसा भानि आदित्यानामादित्यानागुस्थाने स्वतेजसा भानि सतागुं सत्यानाम् आदित्यानागुस्थाने स्वतेजसा भानि अभिधोन्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागुस्थाने स्वतेजसा भानि अर्भूणामादित्यानागुस्थाने स्वतेजसा भानि विश्वेशान् देवानाम् आदित्यानागुस्थाने स्वतेजसा भानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसा भानि ओं भूर्भुवस्वः रश्मयो वो मिथुनं मानो मिथुनगुं रेड्ढवम् ओं भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सर्वेषां सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु तथास्तु। ओं आरोगस्य स्थाने स्वतेजसा भानि भ्राजस्य स्थाने स्वतेजसा भानि पटरस्य स्थाने स्वतेजसा भानि पतंगस्य स्थाने स्वतेजसा भानि स्वर्णरस्य स्थाने स्वतेजसा भानि ज्योतिषीमतस्य स्थाने स्वतेजसा भानि विभासस्य स्थाने स्वतेजसा भानि कश्यपस्य स्थाने स्वतेजसा भानि ओं भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेड्ढवं श्री भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण परब्रह्मणे नमः। अनुग्रह प्रसाद सिद्धिरस्तु। ओं अथवायोरेकादश पुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागुं रुद्राणागुस्थाने स्वतेजसा भानि व्यवदातानागो रुद्राणागुस्थाने स्वतेजसा भानि वासुकिवैद्युतानागो रुद्राणागुस्थाने स्वतेजसा भानि रजतानागो रुद्राणागुस्थाने स्वतेजसा भानि परुषाणागुं रुद्राणागुस्थाने स्वतेजसा भानि श्यामानागो रुद्राणागुस्थाने स्वतेजसा भानि कपिलानागो रुद्राणागुस्थाने स्वतेजसा भानि अतिलोहितानागो रुद्राणागुस्थाने स्वतेजसा भानि ऊर्ध्वानागो रुद्राणागुस्थाने स्वतेजसा भानि अवपतन्तानागो रुद्राणागुस्थाने स्वतेजसा भानि वैद्युतानागो रुद्राणागुस्थाने स्वतेजसा भानि
प्रभ्राजमानी नागो रुद्राणी नागुस्थाने स्वतेजसा भानि व्यवदाती नागो रुद्राणी नागुस्थाने स्वतेजसा भानि वासुकि वैद्युती नागो रुद्राणी नागुस्थाने स्वतेजसा भानि रजता नागो रुद्राणी नागुस्थाने स्वतेजसा भानि परुषा नागो रुद्राणी नागुस्थाने स्वतेजसा भानि श्यामा नागो रुद्राणी नागुस्थाने स्वतेजसा भानि कपिला नागो रुद्राणी नागुस्थाने स्वतेजसा भानि अतिलोहिती नागो रुद्राणी नागुस्थाने स्वतेजसा भानि वैद्युती नागो रुद्राणी नागुस्थाने स्वतेजसा भानि ओं भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेड्ढवम् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु सर्वेषां श्री पद्मनी संज्ञा छायोषा समेत सवितृ सूर्य नारायण प्रसाद सिद्धिरस्तु तथास्तु। नहीं, हवन 12 बजे को करेंगे, 11, 12, 12 o'clock। साईं जी नहीं यार, अभी हमें खुद अर्चना करना है, उनको बीमार है। विष्णुर्विष्णुः ओम अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अजिरा प्रभव उपदिश्यस्य स्थाने स्वतेजसा भानि नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पंक्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भानि विसर्पिण उपदिश्यस्य स्थाने स्वतेजसा भानि ओं भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेड्ढवम् ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु सर्वेषां श्री पद्मनी संज्ञा छायोषा समेत सवितृ सूर्यनारायणानुग्रह प्रसाद सिद्धिरस्तु। ओम दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पे नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादे नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादे नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतकृतवित्येते ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु सर्वेषां सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम इंद्रघोषा वो वसुभिः पुरस्तादुपदधतां मनोजवसो वः पितृभिर्दक्षिणत उपदधतां प्रचेता वो रुद्रैः पश्चादुपदधतां विश्वकर्मा व आदित्यैरुत्तरत उपदधतां तुष्टा वो रूपैरुपरिष्टादुपदधतां संज्ञानं वः पश्चादिति आदित्यः सर्वोऽग्न्यः पृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्येव एवाह्यग्ने एवाहि वायो एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु श्री पद्मनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। లోపల పట్టా వేయించుకోవాలి। विष्णु ओम आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करद्धया वायुवश्वारश्म्यपदयः मरीत्स्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुत महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसुवरीः पुत्रवत्वाय मे सुत अपाश्निष्णिमपारक्षः अपाश्निष्णिमपारघम् अप आघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजीतागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत भद्रं कर्णेभिः शृणुयाम देवाः
भद्रं पश्येमाक्षभर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माते व्योमसन्दृशि ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सर्वेषां श्री पद्मिनी संज्ञा छाया उषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनौ आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनौ आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चंद्रमा वा अपामायतनम् आयतनवान् भवति यश्चंद्रमस आयतनं वेद आयतनवान् भवति आपो वै चंद्रमस आयतनौ आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो अप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोकाप्सु प्रतिष्ठिताः तदेशाभ्यनुक्ता अपागुं रसमुदयगुं सन्नं सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपागुं रसः ते मुष्मिन्नादित्ये समाभृताः जानुदग्नेमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्फदघ्नं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्गुस्तीर्य तस्मिन् विहायसे अग्निं प्रणयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एताभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्धस्म वा आहुष्यण्डिलाः कमग्निञ्चनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कमग्निञ्चनुते सावित्रमग्निञ्चिन्वानः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चनुते नाचिकेतमग्निञ्चिन्वानः प्राणान् प्रत्यक्षेण कमग्निञ्चनुते चातुर्होत्रियमग्निञ्चिन्वानः ब्रह्म प्रत्यक्षेण कमग्निञ्चुनुते वैश्वसृजमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कमग्निञ्चुनुते उपानुभाक्यमाशुमग्निञ्चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वान इति
य एवासौ इतश्चामुतश्चाव्यतिपाति तमिति यो अग्नेर्मिथूया वेद मिथुनवान् भवति य एव आपो वाग्नेर्मिथूया मिथुनवान् भवति य एवं वेद। भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सर्वेषां श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम आपो वा इदमासन् सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तत इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनुक्ता कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमं यदासीतु सतो बन्धुमसति निरविन्दन् हृदि प्रतीष्य कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद सतपोदप्यत सतपस्तप्त्वा शरीरमधूनुत तस्य यन्मागुं समासीतु ततो ऋणाः केतवो वातरशन ऋषय उदतिष्ठन् येन खाः ते वै खानसाः ये वालाः ते वालखिल्याः यो रसः सोपाम् अंतरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीत् मम वै त्वं मागुंसा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीत् त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अंजलिना पुरस्तादुपादधात् एवाक्येवेति तत आदित्य उदतिष्ठतु सा प्राचीदिको अथारुणः केतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिको अथारुणः केतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिको अथारुणः केतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इंद्र उदतिष्ठतु सोदीचीदिको अथारुणः केतुर्मध्य उपादधात् एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्दिको अथारुणः केतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोर्ध्वादिको याभिप्रशो विपरापतन् ताभ्यो सुरारक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रभ्यो हि ते समभवन् तदेषाभ्यनुक्ता आपोह यद्बृहतेर्गर्भमायन्नु दक्षं दधाना जनयन्ति स्वयंभुं तत इमेऽध्यसृज्यन्त सर्गाः अद्भ्यो वायदगुं समभूत् तस्मादिदगुं सर्वं ब्रह्म स्वयं भविते तस्मादिदगुं सर्वगुं शिथिलमिव ध्रुवमिव भवतु प्रजापतिर्वावततु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेषाभ्यनुक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा अर्थस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवं वेद। भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। सर्वेषां श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम चतुष्टय्य आपो गृह्णाति चत्वारि वापागुं रूपाणि मेघो विद्युत् स्तनयित्नुर्वृष्टिः तान्येवावरुन्धे आतपति वर्ष्या गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवर्त्यस्य आपः मुखत एव ब्रह्मवर्त्यसमवरुन्धे तस्मान्मुखतो ब्रह्मवर्त्यसितरः कूप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्मात् दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतिरिव आकूजतिरिव धावन्ति ओज एवास्योत्तरतो दधाति तस्मादुत्तरोर्ध ओजस्वितरः संभार्या गृह्णाति तामध्यय उपदधाति इयं वै संभार्या अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपदधाति असौ वै पल्वल्याः
अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणाः केतवो वातरशना ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनुक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतिष्ठति य एतमग्निञ्चनुते यौ चैनमेवं वेद भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु सर्वेषां सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु तथास्तु। ओम जानुदग्नेमुत्तरवेदीं खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वाव आस्ति यावदेततु यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेधमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपस्सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करद्धिया इति वायुवश्वारश्म्यपतयः लोकं प्रणच्छद्रं प्रण यास्तिस्रः परमजाः इंद्रघोषा वो वसुभिरेवाह्येवेति पंचचितय उपदधाति पांक्तोऽग्निः यावानेवाग्निः तञ्चनुते लोकं प्रणया द्वितीयामुपदधाति पंचपदा वै विराट् तस्या वा इयं पादः अंतरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतिष्ठति य एतमग्निञ्चनुते यौ चैनमेवं वेद भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु सर्वेषां श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम अग्निं प्रणयोपसमाधाय तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति अधः स्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यननुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि कमग्निञ्चनुते सत्रियमग्निञ्चिन्वानः कमग्निञ्चनुते सावित्रमग्निञ्चिन्वानः कमग्निञ्चनुते नाचिकेतमग्निञ्चिन्वानः कमग्निञ्चनुते चातुर्होत्रियमग्निञ्चिन्वानः कमग्निञ्चनुते वैश्वसृजमग्निञ्चिन्वानः कमग्निञ्चनुते उपानुभाग्यमाशुमग्निञ्चिन्वानः कमग्निञ्चनुते इममारुणकेतुकमग्निञ्चिन्वान इति वृषा वा अग्निः वृषाणो सग्गुस्फालयेत् हन्येत आस्य यज्ञः तस्मान्नानुषध्यः सोत्तरवेदिषु क्रतुषु चिन्वेत उत्तरवेद्या गुह्यग्निश्चीयते प्रजाकामश्चिन्वेत प्राजापत्यो वा एष अग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वेत संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वेत आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयावी चिन्वेत आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिचरगुश्चिन्वेत वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति स्तृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वेत एतावद्वाव अस्ति यावदेततु यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वर्षति न धावेत् अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सु मूत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषो अग्निः एतस्याग्नेरणतिदाहाय न पुष्करपर्णानि हिरण्यं वा धितिष्ठेतु एतस्याग्नेरणभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निञ्चिनुते यौ चैनमेवं वेद ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु सर्वेषां श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु।
ओम इमानुकं भुवनासीषधेम इंद्रश्च विश्वे च देवाः यज्ञञ्च नस्तन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सहसीषधातु आदित्यैरिन्द्रः सगणो मर्द्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभव जमामुहुः सुखादेन्दुः खनिधनां प्रतिमुञ्च स्वस्वां पुरं मरीचयस्वायम्भुवाः ये शरीराण्यकल्पयन् ते ते देहं कल्पयन्तु मा च ते क्षयास्मतीरिषतु उत्तिष्ठतमा स्वप्ता अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सयुजोषसः युवा सुवासाः अष्टाचक्रानवद्वारा देवानां पूरयोद्धया तस्यागुं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मा विवेशा पराजिता पराङ्यत्यज्यामयी पराङ्यत्यनाशकी इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्द्रयते यद्योषिद्यत्पतिव्रता अरिष्टं यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुतासश्रुतासश्च यज्वानो येऽप्य यज्वनः स्वर्यन्तो नापेक्षन्ते इंद्रमग्निञ्च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरदात् पृश्निभिः अपेतवीत विचसर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्ववसानमस्मै नृम्णन्तु नृपात्वर्यः अकृष्टाये च कृष्टजाः कुमारीषु कनीनीषु जारिणीषु च ये हिताः रेतः पीता आण्डपीताः अंगारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अधो यद्ब्रह्मविलभं पितॄणाञ्च यमस्य च वरुणस्याश्विनोरग्नेः मरुताञ्च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहाहिता। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु। सर्वेषां श्री पद्मिनी संज्ञा छायोषा समेत सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम विशीर्ष्णीं गृध्रशीर्ष्णीं च अपेतो निरुतिगुंहतः परिबाधग्गुश्वेत कुक्षौ निजंघगुं शबलोदरं सतान् वात्स्याय यासः अग्ने नाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्युं कृत्याञ्च दीधिरे रथेन किगुं शुकावता अग्ने नाशय सन्दृशः। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु। श्री सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम पर्जन्याय प्रगायत दिवस्पुत्राय मेढुषे सनो यवसमिच्छतु इदं वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोत मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुपिप्पला ओषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यः पुरुषेणाम्। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु। सर्वेषां सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम पुनर्मामयित्वेन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमा पुनर्द्रविणमयितुमा यन्मेद्यरेतः पृथिवीमस्कानो यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वर्चसे यन्मे रेतः प्रसित्स्यते यन्म आजायते पुनः तेन मामृतं कुरु तेन सुप्रजसं कुरु। ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयातु। सर्वेषां सवितृ सूर्यनारायण प्रसाद सिद्धिरस्तु। ओम अभ्यस्तिरोधा जायत तव वैश्रवणः सदा तिरोधेहि सपत्नान्नः ये अपोष्णन्ति केचन त्वाष्ट्रीं मायां वैश्रवणः रथगुं सहस्रबन्धुरं पुरुश्चक्रगुं सहस्राश्वम् आस्थायाहि नो बलिं यस्मै भूतानि बलिमावहन्ति धनङ्गावो हस्ति हिरण्यमश्वानु असामसुमतौ यज्ञयस्य श्रियं बिभ्रतोन्न मुखीं विराजं सुदर्शने चक्रौञ्चे च
मैनागे च महागिरौ सतद्वाट्टारगमन्ता सगुंहार्यन्नगरन्तव इति मन्त्राः कल्पोत ऊर्ध्वं यदि बलिगुं हरेतो हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अथ बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं मयि श्रवणः ब्राह्मणा वयग्गुस्मः नमस्तेस्तु मामाहिगुंसि अस्मात् प्रविश्यान्नमद्धीति अथ दमग्निमादधीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भवस्वः सर्वेषां लोकानामाधिपत्ये सीदेति अथ दमग्निमिन्धीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूस्वः तिरोधा भुवस्वः तिरोधा स्वस्वः तिरोधा भूर्भवस्वस्वः यस्मिन्नस्य काले सर्वा आहुतिर्हुता भवेयुः अपि ब्राह्मणमुखेन तस्मिन्नः काले प्रयुञ्जीत परसुप्तजनाद्वेपि मास्म प्रमाद्यन्तमाध्यापयेत् सर्वार्थाः सिद्ध्यन्ते य एवं वेद क्षुध्यन्निदमजानतां सर्वार्थाः न सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तरहृदये श्रितः तस्मा इममग्रपिण्डं जुहोमि समेऽर्थान् मा व्यवधेत् मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती मातेव्योमसन्दृशी ओं भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सवितृसूर्यनारायण प्रसाद सिद्धिरस्तु। ओं संवत्सरमेतद्व्रतं चरेत् द्वौ वा मासौ नियमः समासेन तस्मिन् नियमविशेषाः त्रिश्रवणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहरहर्वा भैक्षमश्नीयात् औदुम्बरेभिः समिद्भिरग्निं परिचरेत् पुनर्मामयित्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चंद्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाः काण्डऋषयः अरण्ये धीयीरन् भद्रं कर्णेभिर्द्वे जपित्वा महानाम्नीभिरुदकगुं सग्गुस्पर्श्य तमाचार्यो दद्यात् शिवानश्यन्तम्